राक्षसधर्मः। दृढव्रती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शाखायां लम्बमानं शवं स्कन्धे आरोप्य यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, भवतः सहनाशक्तिः अपूर्वा। कठिनातिकठिनं परिश्रमं कर्तुम् अपि समर्थः भवान्। यत् अपेक्ष्यते तत् प्राप्तुं सामर्थ्यम् अपि अस्ति भवतः। अतः सर्वथा प्रशंसार्हः एव भवान्। तथापि भवतः व्यवहारविषये मां बाधते कश्चन सन्देहः। युक्तायुक्तनिर्णयसामर्थ्यं सदसद्विवेकः च किं भवतः अस्ति? केचन अदृष्टवशात् कालवशात् वा वर्धमानाः आकाशस्पर्शिनः भवन्ति, स्वर्गसुखं च प्राप्नुवन्ति। क्वचित् दानवाः अपि एवं व्यवहरन्ति, किन्तु तेषु केचन प्राप्तम् अपि स्वर्गसुखं विशेषावकाशं च अविचार्य दूरीकुर्वन्ति। भवतः मार्गायासपरिहारार्थं विवेकवर्धनार्थं च दीर्घबाहुनामकस्य दानवस्य कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं कदाचित् कुन्तलदेशे शङ्करशास्त्री नाम कश्चन वृद्धपुरोहितः वसति स्म। कदाचित् सः कस्यचित् धनिकस्य ग्रामं गत्वा पौरोहित्यं समाप्य धान्यदक्षिणादिभिः सह स्वग्रामं प्रत्यागच्छन् आसीत्। त्वरया ग्रामः प्राप्तव्यः इति चिन्तयन् सः अरण्यमार्गे वेगेन पदानि स्थापयन् आसीत्। पर्वतं परिक्रम्य स्थिते मार्गे सः गच्छन् आसीत्। तस्मिन् एव पर्वते गुहायां दीर्घबाहुः नाम राक्षसः निवसति स्म। सः गुहाद्वारसमीपे उपविश्य आहारस्य प्रतीक्षां कुर्वन् आसीत्। बहुभ्यः दिनेभ्यः तेन आहारः न प्राप्तः आसीत्। दूरात् एव आगच्छन्तं शङ्करशास्त्रिणं दृष्ट्वा सः नितरां सन्तुष्टः। सः स्वकीयं दीर्घं हस्तं प्रसार्य कुक्कुटशावकं गरुडः इव शङ्करशास्त्रिणं गृहीत्वा स्वमुखसमीपं नीतवान्। शङ्करशास्त्रिणः कृशतां वृद्धतां च दृष्ट्वा सः स्वगतम् अवदत्, अहो दौर्भाग्यं मम, अद्य आहाररूपेण प्राप्तः एषः कृशः वृद्धः रुचिहीनः च। तथापि सद्यः कालिकीं बुभुक्षां निवारयितुं तु एषः अलम् इति। राक्षसस्य मुखं गुहा इव दृश्यते स्म। दन्ताः च शूलायुधानि इव तीक्ष्णाः दीर्घाश्च आसन्। एतत् सर्वं दृष्ट्वा शङ्करशास्त्री नितरां भीतः। अपायकाले अपि शङ्करशास्त्रिणः बुद्धिः कार्यं कर्तुं समर्था आसीत्। क्षणाभ्यन्तरे तस्य मनसि कश्चन उपायः स्फुरितः। कथञ्चित् एषः सन्तोषितः चेत् मम मुक्तिः भवेत् इति निर्णीयः सः उक्तवान्, दानवेन्द्र, दर्शनमात्रेण ज्ञायते यत् भवतः शक्तिः अपूर्वा इति। अलौकिकशक्तयः अपि भवती सन्ति इति च। अत्र उपविष्टः एव भवान् दूरे स्थितं मां गृहीतवान् यत् तदेव भवतः अपूर्वशक्तिमत्वं द्योतयति। एतादृशं कार्यं देवताः मानवाः वा कर्तुं सर्वथा न अर्हन्ति। दानवेन्द्रमात्रसाध्यम् एतत् इति। एतत् श्रुत्वा सन्तुष्टः राक्षसः अट्टहासं कुर्वन्, अये क्षुद्रमानव, एतादृशसामर्थ्यकारणात् एव मया दीर्घबाहुः इति नाम प्राप्तम्। पश्यतु मम हस्तयोः दीर्घताम्।
इति उक्त्वा अपरं हस्तं प्रसार्य दूरस्थस्य कस्यचित् वृक्षस्य शाखां खण्डयित्वा क्षिप्तवान्। अत्रान्तरे शङ्करशास्त्रिणि धैर्यम् उत्पन्नम् आसीत् एव। सः राक्षसस्य मुखं निर्निमेषं पश्यन् उक्तवान्, अहम् अस्मि वृद्धः ज्योतिषिकः। अतः अल्पे एव काले मया प्राप्यमाणं मरणं मया ज्ञायते एव। यदि मम दुर्बलम् एतत् शरीरं क्षणकालं यावत् वा भवतः बुभुक्षां शमयेत् तर्हि मम जीवनं सार्थकम् एव। तेन मया सुमहत् पुण्यं सम्पादितं भवेत्। अतः मरणात् अल्पा अपि भीतिः नास्ति मम। मम इच्छा अस्ति यत् मम मरणात् पूर्वं भवान् मन्मुखात् स्वजन्मरहस्यं जानातु इति। अतः मम खादने अल्पः विलम्बः कृतः चेत् भवतः एव लाभः स्यात् इति। एतत् श्रुत्वा नितरां सन्तुष्टः राक्षसः शङ्करशास्त्रिणं भूमौ स्थापयित्वा कुतूहलपूर्वकम् उक्तवान्, किं ममापि जन्मनः किञ्चित् रहस्यमस्ति? किं तत् रहस्यम्? उच्यतां तावत् इति। शङ्करशास्त्री त्रिकालज्ञः महाज्ञानी इव व्यवहरन् किञ्चित् कालं राक्षसस्य मुखं निर्निमेषं दृष्टवान्। ततः नेत्रे निमील्य तेन आकाशः दृष्टः। किञ्चित् कालस्य मौनस्य अनन्तरं सः, भवान् जन्मद्वयात् पूर्वम् एतस्य एव कुन्तलदेशस्य राजा शूरसिंहः आसीत्। भवतः शासनस्य श्रेष्ठता अद्यापि गीतरूपेण गीयते जनैः। यदा भवान् राजा आसीत् तदा भवतः कीर्तिः दिगन्तविश्रान्ता भवति स्म। क्रोधशीलस्य ऋषेः शापस्य कारणतः भवता एतत् राक्षसजन्म प्राप्तम्। इदानीं गृहास्था कठिनशीला एव भवतः सिंहासनम्। क्व सः पराक्रमी शूरसेनः? क्व भवान् निकृष्टं जीवनं यापयन् राक्षसः दीर्घबाहुः? भवतः एतां दुरवस्थां दृष्ट्वा अहं नितरां खेदम् अनुभवामि इति उक्तवान्। नरभक्षणात् एव जुगुप्सितः यथा भवेत् तथा कृतं चेत् मम प्राणाः रक्षिताः एव इति शङ्करशास्त्रिणः चिन्तनम् आसीत्। मद्विषये खेदः प्राप्तव्यः नास्ति मनुष्यमित्र। मदीयं पुण्यजन्मरहस्यं ज्ञातं यत् सः तु महतः सन्तोषस्य विषयः। किं मम अग्रिमजन्मविषये अपि भवान् किमपि वक्तुं शक्नुयात्? एतस्मात् राक्षसजीवनात् मम मुक्तिः कदा इति पृष्टवान् दीर्घबाहुः। गाम्भीर्येण शिरः चालयन् उक्तवान् शङ्करशास्त्री, मुक्तेः मार्गस्तु अस्ति। यः शापं दत्तवान् सः एव शापविमुक्तमार्गम् अपि दर्शयेत्। मम अन्तर्दृष्टिः वदति यत् सः इदानीं हिमालये तपः करोति इति। अतः भवतः शापात् मुक्तिः असाध्या एव। तदर्थं कृते वा चिन्ता? यदि भवान् इच्छेत् तर्हि राक्षसरूपी सन् एव राजा भवेत्। यदि भवान् राजा भवेत् तर्हि भवतः कष्टानि समाप्तानि भवेयुः। गुहायाः पुरतः उपविश्य आहारस्य प्रतीक्षा करणीया न भविष्यति। प्रतिदिनं रुचिकरः आहारः, यथेच्छं मद्यपानं कर्तुं शक्यम्, धर्तुम् उत्तमानि वस्त्राणि प्राप्यन्ते, सुन्दराणि आभरणानि धर्तुं शक्यानि। सेवार्थम् असङ्ख्याः सेवकाः सदा सन्नद्धाः भवन्ति। शङ्करशास्त्रिणः वचनस्य श्रवणात् दीर्घबाहोः मनसि राजत्वप्राप्तिविषये इच्छा उत्पन्ना। राजत्वप्राप्त्यनन्तरं यत् भोजनं प्राप्येत तस्य स्मरणतः तस्य मनः खिन्नं जातम्। सः शङ्करशास्त्रिणं पृष्टवान्, अत्र भोजनार्थं किं मानवाः प्राप्येरन्?
मया तु प्रतिदिनं त्रयः मानवाः भोजनार्थम् अपेक्ष्यन्ते। मम एषः व्यवहारः प्रजानाम् अप्रीत्यै भवेत् खलु इति। एषा अपि न महती समस्या। राज्ये इदानीं जनसङ्ख्या अधिका अस्ति। भोजनद्वयस्य प्राप्त्यर्थम् अपि बहवः कष्टम् अनुभवन्तः सन्ति। भोजनाभावतः केचन म्रियन्ते अपि। तथा ये बुभुक्षां म्रियन्ते तेषां मरणं निश्चितम्। ते भवतः आहाराः भवन्तु। तेन भवतः आहारसमस्या परिहृता। देशे जनसङ्ख्या अपि निगृहीता भविष्यति। अतः जनसङ्ख्यानियन्त्रणहेतुकः भवतः प्रयत्नः प्रजानां सन्तोषाय एव भविष्यति इति उक्तवान् शङ्करशास्त्री। राक्षसः पुनः पृष्टवान्, तदस्तु, इदानीं यः राजा अस्ति तस्य का गतिः इति। भवन्तं दृष्ट्वा सः भीतः सन् विना विरोधं राज्यं दद्यात्, अथवा भवान् तम् एव खादित्वा सिंहासनारोपणं कर्तुं शक्नुयात्, अथवा राजा एव स्वयं भवते राज्यं ससन्तोषं यथा अर्पयेत् तथा अहं योजनां करिष्यामि। तद्विषये भवतः चिन्ता किमर्थम्? राजधानीं भवान् आगच्छति चेत् सर्वम् अभीष्टं सिद्धम् इव इति उक्तवान् शङ्करशास्त्री। अप्रयत्नेन एव राजत्वं यदि प्राप्येत सर्वविधसुखानि ततः यदि विनायासेन प्राप्येरन् तर्हि राजधानीं प्रति गमनेन का हानिः इति चिन्तितवान् राक्षसः। यदि एषः अरण्यात् बहिः नीयेत तर्हि प्राणरक्षणार्थं कोऽपि उपायः कर्तुं शक्येत। अरण्ये राक्षसशक्तेः एव जयः, अरण्यात् बहिः तु बुद्धिशक्तेः जयः अपि भवितुम् अर्हति इति चिन्तनम् आसीत् शङ्करशास्त्रिणः। ततः उभौ अपि राजधानीं प्रति प्रस्थितवन्तौ। अरण्यमार्गे गमनसमये भीत्या परितः पश्यन् जागरूकतया गच्छन् आसीत् शङ्करशास्त्री। किन्तु अरण्यं यदा अतिक्रान्तं तदा विना भीतिं निश्चिन्ततया पदानां स्थापनम् आरब्धवान् सः। एतत् अंशं राक्षसः लक्षितवान् एव। सः एतस्य कारणं पृष्टवान्। तदा शङ्करशास्त्री उक्तवान्, अरण्ये व्याघ्रः सिंहादयः क्रूरजन्तवः भवन्ति। ते आहारार्थं यदा कदाचित् अपि अस्माकम् उपरि आक्रमणं कर्तुम् अर्हन्ति। अतः अहं जागरूकतया गच्छन् आसम् अरण्ये। अरण्यात् बहिः तु तेषाम् आक्रमणस्य सम्भावना नास्ति, अतः निश्चिन्तः अस्मि इति। किं वन्यजीविनः क्रूरपशवः अरण्यात् बहिः आगन्तुं न अर्हन्ति इति कुतूहलेन पृष्टवान् राक्षसः। तदा शङ्करशास्त्री हसन् उक्तवान्, दानवेन्द्र, मीनानां वासः जले, मनुष्याणां वासः ग्रामे नगरे च। एवम् एव व्याघ्रः सिंहादीनां निरापादं व्यासस्थानम् अरण्यम् एव। यदि ते ग्रामं नगरं वा आगच्छेयुः तर्हि मानवाः तान् मारयेयुः। एवम् एव मानवाः यदि अरण्यं प्रविशेयुः तर्हि हिंस्रपशवः मानवान् मारयेयुः। अतः स्वस्थाने स्थितिः एव सर्वेषां क्षेमाय। एषः एव सृष्टिधर्मः इति। तौ अग्रे गतवन्तौ। कस्याचित् नद्याः तीरे स्थितं किञ्चित् गुरुकुलं ताभ्यां प्राप्तम्। तत्र केचन व्यायामनिरताः आसन्। पुनः केचन धनुर्विद्याभ्यासे निरताः आसन्। अन्ये केचन खड्गविद्याम् अभ्यस्यन्तः आसन्। गुरुः सुप्रतिभः दूरे उन्नते आसने उपविश्य सर्वं परिशीलयन् आसीत्। एतत् सर्वं दृष्ट्वा आश्चर्यम् अनुभवन् राक्षसः पृष्टवान्, किम् अत्र प्रवर्तमानम् अस्ति पण्डितवर्य इति।
एतत् गुरुकुलम्। विविधदेशेभ्यः समागताः राजकुमाराः अत्र विद्याभ्यासं कुर्वन्ति। शस्त्रविद्या शास्त्रविद्या च अत्र बोध्यते। अयोध्या कोसल गान्धारादिदेशानां राजानः अपि एतस्य शिष्याः एव। ते सर्वे एतं परमपूज्यं भावयन्ति। यदि गुरुः इच्छेत् तर्हि सः चक्रवर्ती भवेत्। सर्वे राजानः स्वसम्पत्तिं राज्यं च तस्य पदतले समर्पयेयुः। किन्तु गुरुः तादृशं न इच्छति। सर्वथा निःस्पृहः सः इति विवरणं दत्तवान् शङ्करशास्त्री। तादृशसामर्थ्यवान् अपि एषः सुप्रतिभः किमर्थम् एवम् अकिञ्चनः इव अरण्ये कुटीरे वसति? किमर्थं वा दारिद्र्यजीवनं यापयति सः? किमर्थं वा सः राजा न जातः? इति कुतूहलेन पृष्टवान् राक्षसः। आचार्यः सुप्रतिभः शस्त्रशास्त्रनिपुणः सर्वराजपूज्यः च यथा अस्ति तथैव ज्ञानी अपि अस्ति। सः जानाति यत् राज्यपालनं मम धर्मः न, विद्यादानम् एव मम धर्मः इति। सर्वे यदि स्वधर्मं पालयन्ति तर्हि एव लोकस्थितिः उत्तमा भवेत्। सूर्य चन्द्र वायु मेघादयः सर्वे प्रकृतिधर्मं पालयन्ति। सृष्टिचक्रम् एव धर्मावलम्बी अस्ति इति उक्तवान् शङ्करशास्त्री। एतत् श्रुत्वा राक्षसः गमनं स्थगयित्वा किञ्चित् कालं मौनेन स्थितवान्। अनन्तरं वेगेन अरण्याभिमुखं प्रस्थितवान् एव। एतद्दृष्ट्वा आश्चर्यम् अनुभवन् शङ्करशास्त्री उच्चस्वरेण तम् उक्तवान्। भोः दानवेन्द्र, किमर्थं प्रतिगमनम्? कुत्र गम्यते भवता? इति। राक्षसः तु विना प्रतिवचनं वेगेन ततः निर्गतवान् एव। बेतालः एवं कथां समाप्य अवदत्, अये राजन्, दीर्घबाहुः राजा भवितुम् इच्छन् अरण्यं परित्यज्य शङ्करशास्त्रिणा सह राजधानीं प्रति प्रस्थितवान् आसीत्। किन्तु सुप्रतिभस्य विषयस्य श्रवणस्य अनन्तरं सः किमर्थं प्रतिगतवान्? सुप्रतिभस्य शास्त्रनिपुणाः शिष्याः मारयेयुः इति किं भीतः सः? अथवा स्वप्राणरक्षणार्थं शङ्करशास्त्री माम् अपाये पातयन् अस्ति इति चिन्तितवान् स्यात् वा सः? यद्येवं तर्हि शङ्करशास्त्रिणं खादितुम् अशक्ष्यत् सः। किन्तु तेन तदपि न कृतम्। किमर्थं तथा? एतेषां प्रश्नानां समुचितम् उत्तरं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनेन स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, शङ्करशास्त्री यथा यथा सयुक्तितं धर्मस्वरूपम् उक्तवान् तथा तथा राक्षसस्य ज्ञानं धर्मविषये विसृतम्। अरण्ये वासः वन्यपशूनां धर्मः यथा, नगरेषु ग्रामेषु च वासः मनुष्याणां धर्मः यथा, गुरोः ज्ञानदानं धर्मः यथा, तथैव राक्षसस्य धर्मः भवति। अरण्ये गुहायां वासः, न तु राजपदे स्थितिः इति सः अवगतवान्। राजत्वप्राप्तीच्छा राक्षसधर्मविरुद्धः इति सः सम्यक् अवगतवान्। अतः एव सः अरण्यं प्रति गतवान्। शङ्करशास्त्री ज्ञानदाता गुरुः, गुरोः पीडनम् अधर्मम् इति चिन्तयन् सः शङ्करशास्त्रिणं न खादितवान् इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथा पूर्वं वृक्षशाखाम् अवलम्बितवान्।